श्रीलितासहस्रनामस्तोत्रं न्यासः अस्य श्रीलितासहस्रनामस्तोत्रमालामन्त्रस्य वशिन्यादिवाग्देवता ऋषयः अनुष्टुप्छन्दः श्रीललिता परमेश्वरी देवता श्रीमद्वाग्भवाकूटीतिबीजं मध्यकूटीतिशक्तिः शक्तिकूटेतिकीलकं शक्ति श्रीलिता महात्रिपुरसुन्दरीप्रसादसिद्धिद्वारा चिन्तितफलाव्याप्त्यर्थे जपे विनियोगः ध्यानम् सिन्दूरारुणविग्रहां त्रिनयनां माणिक्यमौलिस्फुरत् तारानायकशेखरां स्मितमुखी मापीनो वक्षोरुहां पाणिभ्या मलिपूर्णरत्नचषकं रक्तोत्परविभ्रतीं सौम्यां रत्नघटस्तरक्तचरणां ध्यायेत्परामम्बिकाम् अरुणां करुणातरङ्गिताक्षीं धृतपाशां कुशपुष्पबाणचापाम् अणिमादिभिरावृतां मैखैः अहमद विभा ध्यामस्थ विकसिदना पद्मत्रयताक्षी हेमंभा पीतवस्त्र करकितलसधेम पद् वराी सर्वालंकारुक्ता सततम भयदा भक्तनम्रा भाननी श्रीविद्या शातमूर्ति सकलसुरणुतासंपात्रत्रीं साकुङ्कुमविलेपनामलिकचुम्बिकस्तूरिकां का समन्दहसितेक्षणां सशरचापपाशाङ्कुशां मरणमाल्यभूषां वरां जपाकुसुमभासुरां जपविधौ स्मरेदम्बिका अथ श्रीलितसहस्रुनामस्तोत्रम् ॐ ऐं ह्रीं श्रीं ॐ श्रीमाता श्रीमहाराज्ञी श्रीमत्सिंहासनेश्वरी चिदग्निकुण्डसम्भूता देवकार्यसमुद्यताम् उद्यद्भानूसहत्राभा चतुर्बाहु समन्वितां रागस्वरूपपाषाढ्या क्रोधाकाराङ्कुशोज्ज्वलां मनोरूपेक्षुकोदण्डा पञ्चतन्मात्रसायकां निजारुणा प्रभापुरा मज्जद्ब्रह्माण्डमण्डलां चम्पकाशोकपुन्नागासौगन्धिकालसत्कचां गुरविंदमणिश्रेणी कनकोटिर्मंडिता अष्टमी चंद्र विभ्राज तलिकस्थला शोभिता मुखचंद्र कलंकाभ मृगानाशेषक वदन स्मरा मंगल्याृह तोरण चु्लिका वक्रलक्ष्मीपरीवा चलनी नाभलोचनावा चंपका पुष्पा भा नासा दंड विराजिता ताराकान्तितिरस्कारी नासाभरणभासुरां कदम्बमञ्जरीकृप्ता कर्णपूरमनोहरां ताटाङ्कयुगलीभूता तपोनोडुपामण्डलां पद्मरागशिलादर्शा परिभावी कपोलभूः नवविद्रुमिम्बश्री न्यक्कारीयदनच्छदां शुद्धाविद्याङ्कुराकारा द्विजापङ्क्तिद्वयोज्ज्वलां कर्पूरवीटिकामोदा समाकर्षी दिगन्तराम् निजसल्लाप मधुर्य निर्भास्थितक मंदस्मता पुरा मज्जत अनाकलिता अनाकिता सादृश्या चुभुकश्री विराजिता कामेश्धा मांगल्यसूत्र शोभिता कंधरा कनकांगदकूरकम भुजान्वितता रनग्रवेयिता का लोल मुक्ता फलाता कामेश्वरा प्रेमरत्नमणी प्रतिपण स्तनी नाभ्या लता फलाकुचद्वयी कुचद्वयी लक्ष्यरोमा लताधारता समुन्नेया मध्यमां स्तनाभारा दलन्मध्या पट्टबन्धा वलित्रया अरुणारुणा कौसुम्भावत्रभासत्कटीतटी रत्नकिङ्किणिकारम्या रशनादामभूषितां कामेशज्ञाता सौभाग्यमार्दोरुद्वयान्वितां माणिक्यमुकुटाकारा जानुद्वया विराजिताम् इन्द्रगोपा परिक्षिप्ता स्मरातुणा भजङ्खिका गूढगुल्पा कूर्मपृष्ठा जयिष्णु प्रपदान्विता नखधिति सञ्चन्ना नमज्जनातमोगुणां पदद्वया प्रभाजाला पराकृता सिञ्जाना मणिमञ्जीरा मण्डिता श्रीपदाम्बुजा मराली मन्दगमनामहालावण्यश्रीविधिः सर्वारुणानवध्याङ्गी सर्वाभरणभूषिताम् शिवा कामेशरा शिवा सुमेरु मध्या श्रृंगस्थ श्रीम्नगर नायिका चिंतामणि गृहा पंचब्रह्म समस्थिता महापद्माटवी संस्था कदंब वनवासी सुधा सागरा मध्यस्थ काम कामदाइनी देशश्रीगणसंघातायात्म भंडासुरा उध्योगुक्ता शक्ति सेना सबंता संपत्की साररूढ़ सिंधूर व्रज सेता अश्वाूाधिष्टता श्वाकोटिकोटिभिरावृता चक्रराजरथारूढ़ सर्वायुरी जेयच्र रथारूढ़ मंत्रिणी पीसेविता किचक्र रथारूढ़ दंडनाथ पुरस्कृता ज्वाला मालिनी काक्षिप्ता हन्य प्राकारमध्यगां भण्डसैन्यावधिोद्युक्ता शक्तिविक्रम हर्षितां नित्या पराक्रमा टोपा निरीक्षण सुमुत्सुकां भण्डपुत्रावध्योद्युक्ता बालाविक्रमनन्दिता मन्त्रिण्यम्बा विरचिता विशङ्गवधतोषितां विशुक्रपर्णहरणही वीर्यनन्दितां कामेश्वरा मुखालोका कल्पिता श्रीगणेश्वराम् महागणेशा निर्भिन्ना विघ्नयन्त्रा प्रहर्षिता भण्डासुरेन्द्रमुक्ता शत्र प्रत्यवर्षिणी कराङ्गुली नखोत्पन्न नारायणदशाकृतिः महापाशुपतास्त्राग्निर्दग्धा सुरसैनिका कामेश्वरास्त्रा निर्दग्धा सभण्डासुराशून्यकां ब्रह्मोपेन्द्रमहेन्द्रादि देवसंतुता वैभवा हरणेत्राग्नि सन्दग्धा कामसञ्जीवनौषधीः श्रीमद्वाग्भवाकूटकूप मुखपंकजा कंठाद कटिपर्यता मध्यकूट स्वरिणी शक्तिकूटकतापन्ना करसिका कुला मूलकूटत्रकमृतकसि पालिनी कुलांगना कुलास्था कौलिणी कुला अकुला समयांतस्था सामयाचारतरा मूलाधारैकनिलया ब्रह्मग्रन्थिभेदिनी मणिपुरान्तरुदिता विष्णुग्रन्थिभेदिनी आज्ञाचक्रान्तरालस्था रुद्रग्रन्थीविभेदिनी सहत्रा राम्बुजारूढा सुधासाराभिवर्षिणी तडिल्लता समुरुचिः षट्चक्रोपरि संस्थिता महाशक्तिः कुण्डलिनी बिसा तन्तु भवानी भावनागम्या भवारण्य भद्रप्रिया भद्रमूर्तिर्भक्तसौभाग्यदायिनी भक्तिप्रिया भक्तिगम्या भक्तिवैश्या भयापहा शाम्भवी शारदाराध्या शर्वणी शर्मदायिनी शाङ्करी श्रीकरी साध्वी शरच्चन्द्रा शातोदरी शान्तिमती निराधारा निरञ्जनां निर्लेप निर्मला नित्या निराकारा निराकुलां निर्गुणा निष्कला शान्ता निष्कामा निरुपप्लवां निमुक्ता निर्विकार निष्पंच निराश्रया निशुद्ध नितबुद्धा निराब्य निरतरा निष्कार निष्क निरुपधिनीश्वरा रागमथनी निर्मद मदनाशिनी निश्चिंता निरहंकारा निर्मो मोहनाशिनी निर्ममा ममता हंत्री पापनाशिनी निशक्रोधा क्रोधशमनी निर्लोभा लोभनाशिनी निःसंशया संशय्घी निर्भवनाशिनी निर्विपा निराबाध निर्भेदेदनाशिनी निर्नाशा मृत्युमथनी निष्क्रिया निष्प्रहा निरायारत दुर्लभा दुर्गमा दुर्गा दुस्साथ्री सुख प्रदा दुष्टदूरा दुराचारशमनी दोषवर्जिता सर्व्ञाच्रकण समानाधिका वर्जिता सर्वमंगला, प्रदा। सर्वेश्वरी सर्वमयी सद्गतिमयींत्र स्वरूपिणी रूपा मनोन्मनी महेश्वरी महादेवी महालक्ष्मी मृडप्रिया महारूपा महापूज्या महापातकनाशिनी महामाया महासत्वा महाशक्तिर्मारति महाभोग महेश्वरिया महावीर महाबला महाबुद्धिर्महािर्महातंत्र महा महामंत्र महायंत्र महासना महाभैरव महाभैरवपूजिता महेश्वर महाकल्प महातांडवसाक्षिणी महाकामेश महिषी महात्रिपुरा सुंदरी चतुपचाराढ़ कलामयी गणसेविता मनुविद्या चन्द्रविद्या चन्द्रमण्डला मध्यगा चारुरूपा चारुहासा चारुचन्द्रा कलाधरां चरा चरा जगन्नाथ चक्रराजनिकेतनां पार्वती पद्मनयना पद्मराग समप्रभां पञ्चप्रेतासनासीना पञ्च पञ्चब्रह्मस्वरूपिणीं चिन्मयी परमानन्दा विज्ञानाघनरूपिणी ध्यानध्यातृध्येयरूपा धर्मा धर्मा विवर्जितां विश्वरूपा जागरणी स्वपन्ती तेजसात्मिका सुप्ता प्राज्ञात्मिका तुर्या सर्वावस्थाविवर्जितां सृष्टिकर्त्री ब्रह्मरूपा गोप्त्री गोविन्दरूपिणी संहारिणी रुद्ररूपातिरोधानकरीश्वरीं सदा शिवानुग्रहदा पञ्चकृत्या परायणां भानुमण्डला मध्यर्था भैरवी भगमालिनी पद्मासना भगवती पद्मनाभा पद्मनाभसहोदरीं उन्मेषा निमिषोत्पन्नविपन्नभुवनावलीं सहस्रशीर्षवदना सहत्राक्षि सहसपात् आब्रह्मकीटचरिणी वर्णाश्रमविधायिनी निजज्ञारूपा निगमा फलप्रदा श्रुतिसीमन्ता सिन्दूरी कृतापादाब्जधूलिका सकलागमसन्दोहा श्रुतिसम्पुटा मौक्तिका पुरुषार्थप्रदा पूर्णा भोगिनी भुवनेश्वरी अम्बिकानादिधना हरिब्रह्मेन्द्रसेवितां नारायणीनादरूपा नामरूपा विवर्जितां ह्रीङ्कारी ह्रीमती हृद्या हेयोपदेयवर्जिता राजा राजार्चिता राज्ञी रम्या राजीवलोचनां रञ्जनी रमणीरस्या रणकिङ्किणी मेखलां रमाराकेन्दुवदना रतिरूपा रतिप्रिया रक्षाकरी राक्षसघ्नी रामा रमणलम्पटा काम्या कामकलारूपा कदम्बकुसुमप्रियां कल्याणी जगति कन्दाकर्णरससागरा कलावती कलालापा कान्ता प्रिया, वरदा वामनयना वारुणी मदवीहला विश्वाधिका वेदवेद्या चरणिवासिनी विधात्री वेदजननी विलासिनी क्षेत्रस्वरूपा क्षेत्रेशी क्षेत्रक्षेत्रज्ञपालिणीं क्षयरुद्धि निर्मुक्ता क्षेत्रपाला समर्चिता विजया विमला वन्ध्या वन्दारुजनवत्सलां वाग्वादिनी वामकेशीभन्निमण्डलवासिनी भक्तिमत्कल्पलतिका पशुपाशविमोचनीं संहृता शेषपाशाण्डा सदाचार प्रवर्तिका तापत्रयाग्नि सन्तप्ता समल्लादना चन्द्रिका तरुणी तरुणीतापसाराध्या तनूमध्य तमोपह चितिस्तक्ष चिदसूपणी स्वात्मालववीभूता ही परा प्रत्यक्ति पश्यी पर मध्यमीपनस हंसका कमीश्वरा प्राणनाडी कृतघ्ना कामपूजिता शुंगार रस संपूर्ण जया जलांधरस्थिता ओड्यानपीठनिलया बिन्दुमण्डलावासिनीं रहो यागक्रमाराध्या रहस्तर्पण तर्पितां सद्यः प्रसादिनी विश्वसाक्षिणि साक्षिवर्जितां षडङ्गदेवतायुक्ता शाङ्गुण्या परिपूरितां नित्यक्लिन्ना निरुपमा निर्वाणा सुखदायिनीं नित्या षोडशिकारूपा श्रीकण्ठार्धा शरीरिणीं प्रभावती प्रभारूपा प्रसिद्धा परमेश्वरी मूलप्रकृतिरव्यक्ता व्यक्तव्यक्ता स्वरूपिणी व्यापिनी विधाकारा विद्या विद्यास्वरूपिणी महाकामेशनयना कुमुदल्लादकौमुदी भक्तहार्दतमो भेदा भानुमद्भानुसन्ततिः शिवादूती शिवाराध्या शिवमूर्तिः शिवङ्करी शिवप्रिया शिवपरा शिष्टेष्टा शिष्टपूजिता अप्रमेय सुप्रकाशा मनोवाचां चिच्छक्तिश्चेतनारूपा जडशक्तिर्जडात्मिका गायत्री व्याहृतिः सन्ध्या द्विजबृन्दनिषेविता तत्वासना ततो पञ्चकोशान्तरस्थिता निःसीमा महिमा नित्ययौवना मदशालिनी मद घूर्णित रक्ताक्षी मद पाटलगण्डभोः चन्दनद्रवा चाम्पेया कुसुमप्रियां कुशला कोमलाकारा कुरुकुल्ला कुलेश्वरी कुलाकुण्डालया कोलमार्गतत्परसेवितां कुमारगणनाथाम्बा तुष्टिः पुष्टिर्मतिर्धृतिः शान्तिः सुतिमती कान्तिर्नन्दिनी विघ्ननाशिनी तेजोवती त्रिनयना लोलाक्षी कामरूपिणी मालिनी हंसिनी चलवासिनी सुमुखी नलिनी सुभ्रूः शोभना सुरणायिका कालकण्ठी कान्तिमती क्षोभिणी सूक्ष्मरूपिणी वज्रेश्वरी वामदेवी वयोवस्था विवर्जितां सिद्धेश्वरी सिद्धविद्या सिद्धमाता शस्विनीं विशुद्धिचक्रा निलया रक्तवर्णा त्रिलोचनां खट्वाङ्गदीप्रहरणावदा नैकसमन्वितां पायसान्नप्रिया तुक्स्था पशुलोका भयङ्करी अमृतादि महाशक्तिं संमृताडाकिनीश्वरी अनाहताब्जनलया श्यामाभावदनद्वया धनुषोज्ज्वलाक्षमालादि धरारुधिर संस्थिता कालरात्र्यादिशक्त्यौघारुता स्निग्धौ धनप्रियां महावीरेन्द्रवरदा राकिण्यम्बा स्वरूपिणी मणिपुराब्ज्रलया वदनत्रय संयुतां वज्रादिका युधोपेता डामर्यादिभिरावृतां रक्तवर्णा मांसनिष्ठा गुणान्नप्रीतमानसां समस्तभक्तसुखदा लाकिण्यम्ब स्वरूपिणी स्वाधिष्ठनाम्बुजगता चतुर्वक्त्रा मनोहरा शूलाध्यायुध सम्पन्ना गर्विता मेधोनिष्ठा मधुप्रीता बन्धिन्यादि समन्वितां दध्यन्नासक्तहृदया काकिनी रूपधारिणीं मूलाधाराम्बुजारूढा पञ्चवक्त्रास्थिसंस्थिताम् अङ्कुशादिप्रहरणा वरादादिनिषेवितां मुग्धोदनासक्तचित्ता साकिन्यम्बा स्वरूपिणी आग्ना चक्राब्धिनिलया शुक्लवर्ण षडानना मज्जा संस्था हंसवती मुख्यशक्तिसमन्विता हरिद्रां नैकर्षिका हाकिनी रूपधारिणी सहस्रदलपद्मस्था सर्ववर्णो पशोभिता सर्वायुधरा शुक्लसंस्थिता सर्वतोमुखी सर्वोदना प्रीतचित्ता याकिन्यम्बा स्वरूपिणी स्वाहा सुधामतिर्मेधा श्रुतिः स्मृतिर्नुत्तमां पुण्यकीर्तेः पुण्यलभ्या पुण्यश्रवणा कीर्तनां पुलोमजार्चिता बन्धमोचिनी बन्धुरालकां विमर्शरूपिणी विद्या व्यादादि जगत्प्रसूः सर्वव्याधिः प्रशमनी सर्वमृत्युनिवारिणीम् अग्रगण्या चिन्त्यरूपा कलिकल्मषा नाशिनीं कात्यायिनी कालहन्त्री कमालाक्षिणि सेवितां ताम्बूल तां मूलपूरितमुखी दाडिनी कुसुमप्रभा मृगाक्षी मोहिनी मुख्या मृडानि मित्ररूपिणी नित्यतृप्ता भक्तनिधिर्नियन्त्री निखिलेश्वरीं मैत्रेयादिवासनालभ्या महाप्रणय साक्षिणीं पराशक्तिः परानिष्ठा प्रज्ञानघनरूपिणी माध्वी पानालसा मत्ता मातृकावृणरूपिणीं महाकैलासनिलयां मृलालां मृदुदोर्लताम् महनीया दयामूर्तिर्महासाम्राज्यशालिनी आत्मविद्या महाविद्या श्रीविद्या कामसेविता श्रीषोडशाक्षरीविद्या त्रिकूटा कामकोटिकां कटाक्षकिङ्करीभूता कमलाकोटिसेविता शिरस्थिता चन्द्रनिभा भालस्थेन्द्रा धनुप्रभा हृदयस्था रविप्रख्या त्रिकोणान्तरदीपिका दाक्षायणी दैत्यहन्त्री दक्षयज्ञा विनाशिनी दरान्दोलिता दीर्घाक्षी दरा हसोज्वलन्मुखीं गुरुमूर्तिर्गुणानिधिर्गुहमाता गुहजन्मभूः देवेशी दण्डनीतिस्था दहाराकाशरूपिणीं प्रतिपन्मुख्या राकान्ता तिथिमण्डला पूजिता कलात्मिका कलानाथा काव्यालापविनोदिनीं सचामरमा वाणी सव्यदक्षिणा सेविता आदिशक्तिरमे आत्मा ब्रह्माण्ड अनेक अनेककोटिब्रह्मांडजरिनी दिव्य विग्रह <coughs> क्ली कवला गुह कल्यादायिनी त्रिपुरा त्रिगद्द्यामूर्तीदशेवरी तिलकांचिता उमा तिलकाचिता उमाशलेन्द्रतनया गौरी विश्वगर्भा सृणगर्भा व्रदा वाग्धीश्वरी ध्यानगम्याेद्या ज्ञानद ज्ञान विग्रह अदृश्य सत्यानंदस्विणी रहिता मुद्रचिता लीलागुप्तब्रह्मंडमंडलां वर्जिता योगिनी योगदा योग्यानंदा युगंधरा इच्छाशक्ति ज्ञानशक्ति क्रियाशक्ति स्वरूपिणी सर्वाधारा सुप्रतिष्ठा सदा सद्रूपारिणी अष्टमूर्तिरजाजैत्री लोकयात्राविधायिनी एकाकिनी भूमरूपा निर्द्वैता द्वैतवर्जिता अन्नदा सुधा रुद्धा ब्रह्मात्मैक्या स्वरूपिणी बृहती ब्राह्मणी ब्रह्मी ब्रह्मानन्दा बलिप्रिया भाषारूपा बृहत्सेना भावा भावा विवर्जिता सुखाराध्या शुभकरी शोभना सुलभा गतिः राजाराजेश्वरी राजदायिनी राज्यवल्लभा राजतृप राजपीठ राजलक्ष्मी ही राजमी कौशनाथ बलेश्वरी साम्राज्यदायिनी सत्यसंधा सागरा मेखला दीक्षिता दैत्यशमनीलोकाशंक सर्वात्री सात्री सचिदनंदी देश काला सर्वगा सर्वमोहिनी सरस्वती शात्रमयी गुहांबा गुह सर्वोपाधिविनिर्मुक्ता सदा शिवपतिव्रता साम्प्रदायेश्वरी साध्वी गुरुमण्डलारूपिणीं कुलोत्तीर्णा भगाराध्या माया मधुवतीमहीं गणाम्बा गुह्यकाराध्या कोमलाङ्गी गुरुप्रिया स्वतन्त्रा सर्वतन्त्रे श्रीदक्षिणामूर्तिरूपिणी सनाकादिसमाराध्या शिवज्ञानप्रदायिनी चित्कलानन्दकलिका प्रेमरूपा प्रियङ्करी नाम पाराण प्रीता नीव विद्याटेशी मिथ्याजगदाधिष्ठना मुक्तिद मुक्तिणी लासी प्रियाल लज्जारंभादिवंदता भवादावा दृष्टि पापारण्य दौर्भाग्यतूलवा तूलाजरध्ताभाग्याचंद्रिका भक्तचितकेकी घना घना रोग पर्वत दारु कुठारिका महेश्वरी महाकाल महाशना महा अपर्णा चंडिका चंडमुंडा मुंडा क्षराक्षरात्मिका क्षराक्षरात्मिकलोकेशी विश्वधारिणी त्रि सुभगा त्रयंबका स्वर्गववर्गद शुद्धा जप पुष्पा निभाकृति ओजोवती धुतिधरा यज्ञ प्रियव्रता दुराराध्या दुराधर्ष पाटली कुसुम प्रिया महती मेरुनिलया मन्दारा कुसुमप्रिया विराराध्या विराड्रूपा व्रजा विश्वतोमुखीं प्रत्यग्रूपा पराकाशा प्राणदा प्राणरूपिणीं मार्ताण्डभैरवाराध्या मन्त्रिणीन्यस्तराजधुः त्रिपुरेशी जयत्सेनानिस्त्रैगुण्या परापरां सत्यज्ञानानन्दरूपा सामरस्यापरायणां कपर्दिनी का कलामाला कामधुकामरूपिणीं कलानिधिः काव्यकला रसज्ञार्सशीविधिः पुष्टा पुरातना पूज्या पुष्करा पुष्करेक्षणां परञ्ज्योतिः परं धामा परामणुः परात्परां पाशहस्ता पाशहन्त्री परामन्त्रा विभेदिनी मूर्ता मूर्ता नित्यतृप्ता मुनिमानसा हंसिका सत्यव्रता सत्यरूपा सर्वन्तर्यामिनी सती ब्रह्माणि ब्रह्मजिरिणी बुहुरूपा प्रसवित्री प्रचंडाग्ना प्रतिष्ठा प्रकटाकृति प्राणेश्वरी प्राणदात्री पंचाशक्तिणी विशृंखला विुक्तर्था वीरमाता वीरत्सूह मुकुंदा मुक्तिनलूल विग्रह रूपिणी भावना भावाग्नी भावचक्रवर्ति छंद सारा शत्रसारा मंत्रसारा तलोदरी उदारकीर्तिदाविभवरणी जन्म मृत्यु जरा दायिनी जनाश्रातिदाय सर्वोपनिषुदुष्टा शांत्यातीतकलाम गंभीर गंभीरा गगनातर्वित गानलोलप कल्पना रहिता कांता, कांता विग्रह कार्याकरण निर्मुक्ता कामकेली तरंगिता कनकनकता टंका लीला विग्रह धारिणी अजाक्षय निर्मुक्ता मुग्धा प्रसादिनी अंतर्मुख सारराध्या बहिर्मुख सुर्लभावर्ग निलयाथ त्रिपुरमालिनी निरामया निरालंबा स्वात्मा सुधाश्रुति संसार निग्ना सुद्धरण पंडिता यज्ञप्रिया यज्ञकर्तृयजास्वू धर्माधार धनाध्यक्षनाधान्य वर्धि विप्रिय विप्रूप विश्वभ्रमण किणी विश्वग्रासा विद्रुमाभा वैष्णवी विष्णुरूपिणी अयो निर्योनिलया कूटस्थकुलरूपिणी वीरगोष् प्रिया वीरा नैष्कर्म्या नादरूपिणीं विज्ञानकर्णा कल्या विदग्धा बैन्दवासना तत्त्वाधिका तत्त्वमयि तत्त्वमर्था सुरूपिणीं सामगानप्रिया सौम्या सदा शिवकुटुम्बिनी सव्यापसव्या मार्गस्था सर्वापद्विनिवारिणी स्वस्था स्वभावमधुरा धीरा धीरा समर्चिता चैतन्यार्घ्या समाराध्या चैतन्या कुसुमप्रियां सदोदिता सदा तुष्टा तरुणादित्या पाटला दक्षिणा दक्षिणाराध्या धरस्मेरा मुखाम्बुजा कौलिनी केवलानर्घ्या कैवल्या पददायिनी स्तोत्रप्रिया श्रुतिमती श्रुतिसंतुता वैभवा मनस्विनी मानवती महेशी मङ्गलाकृतिः विश्वमाता जगद्धात्री विशालाक्षी विरागिणी प्रगलभा परमोदारा परामोदा मनोमयी मनोमयी व्योमकेशी वज्रिणी वामकेश्वरी पंचयज्ञ प्रिया पंच प्रेता मंचाधीशाइ पंचमी पंचभूतेशी पंचसंख्योपचारिणी शाश्वती शाश्वतिया शर्मदा शंभुमोिनी धराधरसुता धनिया धर्मिणी धर्मवर्धिनी लोकातीता गुणातीता सर्वातीता शमका बंधु कुकुसुम प्रख्या बाला लीला विनोदिनी सुमंगली सुखक सुवासिनी सुवासिनी सुसिर्चना प्रीता शोभना शुद्धमानसा बिंदुतर्पण संतुष्टा पूर्वजा पुरांबि दशा मुद्रा साम्यारा श्री वशंक ज्ञान मुद्रा ज्ञानगम्या ज्ञानज्ञेय स्वरूपणी योनिमुद्रा त्रिकण्डेशी त्रिकोणाम्बा त्रिकोणगा अनघाद्भुतचारित्रा वञ्चितार्थप्रदायिनी अभ्यास अतिशयज्ञाता षडध्वातीतरूपिणी अव्याजकरुणामूर्तिर्ज्ञानाध्वान्तदीपिका आबालगोपविदिता सर्वानुल्लङ्घ्यशासना श्रीचक्रराजनलया श्रीमत्त्रिपुरसुन्दरी श्रीशिवा शिवाशक्तिकिरूपिणी ललिताम्बिका एवं श्रीलितादेव्या नाम्नां सहस्रकं जगोः इति श्रीब्रह्माण्डपुराणे उत्तरखण्डे श्रीहयग्रीवगत्यसंवादे श्रीलितासहस्रनामतोत्र कथनं सम्पूर्णम्